आंध्र प्रदेशस्य उपमुख्यमंत्री श्रीनिवासस्य प्रतिनिधिरूपेण अत्र आगतः इति अस्माभिः चिन्त्यते। तिरुपति श्रीनिवासः सः न केवलं श्रीनिवासः परन्तु सः वेङ्कटकृष्णः कृष्ण एव श्रीनिवासरूपेण तिरुपति मध्ये वर्तते। तादृश आंध्र प्रदेशात् उपमुख्यमंत्री यथा उपेन्द्रः वर्तते तद्वत् उपमुख्यमंत्री अत्र आगत्य एतादृश समारम्भे भागम् ऊढवान्। सः अन्यश्च सः कृष्णदेवराय वंशस्थः। अस्माकं विजयनगर कृष्णदेवराय महाराजा यः आसीत् तस्य वंशस्थः अस्माकं पवनकल्याण महोदयः। अतः कृष्ण अनुग्रहस्य विशेष भाजनं पात्रम् इति वयं भावयामः। अस्मिन् सन्दर्भे पवन कल्याण महोदयस्य अभिनव कृष्णदेवराय इति प्रशस्तिं वयं दातुम् उत्सुकाः। यथा कृष्णदेवरायः विजयनगर मध्ये सर्व सनातन धर्मस्य प्रतिष्ठां कृतवान्, व्यासराज अनुग्रहेण कृष्णदेवरायः यथा आदर्श राज्यं कृतवान् तथा अस्माकम् अभिनव कृष्णदेवराय महोदयः पवन कल्याण महोदयः अस्माकं देशे सनातन धर्म रक्षणार्थं विशेष रूपेण यशस्वी भूयात् इति प्रार्थनां कृत्वा इदानीमेव सः कोटिगीता लेखन यज्ञस्य दीक्षामपि स्वीकृतवान्। सोऽपि भगवद्गीता लेखन यज्ञे पात्रं स्वीकृतवान्। ये भगवद्गीता लेखन यज्ञे पात्रं स्वीकृतवन्तः तेषां मनसः अभीष्टं सर्वदा फलति। अतः पवन कल्याण महोदयस्यापि मनसः संकल्पः परिपूर्णः भवतु, गीताचार्य अनुग्रहः विशेषरूपेण भवतु इति आशास्य इदानीं तेषाम् अभिनव कृष्णदेवराय इति प्रशस्तिं वयं श्रीकृष्णानुग्रहरूपेण ददामः। ಶ್ರೀಕೃಷ್ಣ ಮುಖ್ಯ ಪ್ರಾಣದೇವರ